या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्थितिरूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु पुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां नगरेषु या भूते सादं तस्यैव पितृभ्यै नमो नमः। चितिरूपेण च कृष्णमेतद्रक्तसदाय नमस्तस्यै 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 नमो नमः। सुतासुरै पूर्वभिष्टसाङ्गा भासुरेन्धेन दिनेश सेविता करोतु सामसुरेतीश्वरी शुभानि भद्राणि अपहन्तु चापदो जा सर्वदं जगदधापिनि रस्साविनिसारश्रे नमसे याजस्मितावत्फलैव हन्तिरं सर्वापदो भक्तिविनम्रमूर्तिभिः निशीरवाजम् एवं स्वादियुक्तानं देवानं तत्त्वावधि स्नातमभ्राजयोतो ये जाह्नवानि वनन्दनं सा विपितां सुरं देवीं सुरभिस्तेते वया सवीरसमुद्रैव मुनिस्सवा स्वप्तममत्तगीयते संवदत्ते निराकृते देवै समत्ति समरेण निशुम्भेन परायिते शरीरत्पोषात् पर्वता सीताम्बिका कोमस्तेषु तदलोकेषु गीयते तस्यावि गुणायस्तु कृष्णा भूषापि पार्वती कालिकेति समख्यातहिनादरगितस्य तदम्बि।